51st दशकम्। कदाचन व्रजशिशुभिः समं भवानेः वनाशने विहितमतिः प्रगेतरां समावृतो बहुतर वत्समण्डलैः सते मनैः निरगमत् ईशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयातेः उदञ्चितं त्रिभुवनपावनं रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृत भवत् ईक्षणोत्सवः व्यचारयत्यविरलशाद्वले तलेः पशून् विभो भवति समं कुमारकैः अघासुरो न्यरुणद् अघायवर्तिनीः भयानकः सपदि शयनकाकृतिः महाचलप्रतिम तनोर्गृहानिभः प्रसारित प्रथितमुखस्य कानने मुखोदरं विहरण कौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं तत्तनौ पशुपकुले सवत्सके विदन्यिदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणम् आशु रक्षितुं गलोदरे विपुलित वष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचय पशून् विनिर्ययौ क्षणं दिवि त्वत् उपगमार्थम् आस्थितं महासुरप्रभवम् अहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले न ऋतुः अथो जगुत्सुरः सविस्मयैः कमलभवारिभिः सुरैः अनुद्रुतः तदनुगतः कुमारकैः दिने पुनस्तरुणदशाम् उपेयुषीः स्वकैः भवान् अतनुत भोजनोत्सवम् विषाणिकाम् अपि मुरलीं नितम्बकेः निवेशय कबलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकाः बुभोजिथ त्रिदश गुणैः मुदानुतः सुखाशनं तु इह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतः त्रिदशवरैः जगत्पतेः मरुत्पुरीनिलय गतात् प्रपाहि माम्। 52nd दशकम्। अन्यावतार निकरेषु अनिरीक्षितं ते भूमातिरेकम् अभिवीक्ष्य तथा अघमोक्षे ब्रह्मा परीक्षितमनः स परोक्षभावं निन्येथ वत्सकगणान् प्रवितत्य मायाम् वत्सानवीक्ष्य विवशे पशुपोत्करेता आनेतु कामैव धातृ
मतानुवर्ती त्वं सामि भुक्तकबलो गतवां तदानीं भुक्तां स्थिरोधित सरोजभवः कुमारा वत्साहितस्तदनु गोपगणाहितस्त्वं शिक्यादि भाण्डमुरळी गवलादिरूपः प्राग्वत् विहृत्य विपिनेषु चिराय सायं त्वं मायया अथ बहुधा वृजमाययाथ त्वामेव शिक्य गवलादिमयं दधानो भूयस्त्वमेव पशुवत्सक बालरूपः गोरूपिणीभिरपि गोपवधू मयीभिः आसादितो असि जननीभिः अतिप्रहर्षात् जीवं हि कञ्चित् अभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तम् अवाप्य सूनुं प्रीतिं ययुर्न कियतीं वनिताश्च गावः एवं प्रतिक्षण विजृम्भितहर्षभारः निःशेषगोपगणलालित भूरिमूर्तिं त्वाम् अग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोः अपि महान् यवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालाः दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशः प्रतिनवान् मकुटाङ्गदादेः भूषान् चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमला परिलालिताङ्गाः भोगीन्द्र भोगशयनान् नयनाभिरामान् लीला निमीलितदर्शः सनकादियोगी व्यासेवितान् कमलभूः भवतो ददर्श नारायणकृतिम् असङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वम् अवेक्ष्य धाता मायानिमग्नहृदयो विमुमोहयावत् एको बभूविथ तदा कबलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवती धातरि धामयादे पोतैः समं प्रमुदितैः प्रविशन् निकेतं वातालयाधिप विभो परिपाहि रोगात्।